साक्षा जितन्ते पुरुषोत्तमा भक्तवत्सल लोकेशा पाहि मां शरणागतम् संसारेऽस्मिन् महाघोरे कामक्रोधादिपीडितः भ्रमामि भ्रान्तचित्तोऽहं मायया कबलीकृतः कृत्वा बहूनि पापानि पुण्यान्येव महर्निशम् सुखदुःखानुभोक्तास्मि ज्ञानवैराग्यवर्जितः केनापि पुण्यलेशेन सत्सङ्गं समुपागतः श्रुत्वा भागवतं धर्मं कामयेते पदाम्बुजम् योगिनां सुदुराराध्यं ब्रह्मरुद्रादिसेवितं साक्षात् कर्तुं जगन्नाथं कथं त्वां शक्नुयामहम् किञ्चिज्ञोऽहमशक्तोऽहं दीनोऽहं दीनवत्सला सर्वज्ञस्त्वं सर्वशक्तः पाहि मां शरणागतम् व्यर्थमायुर्गतं लोके सीलदो मे कुटुम्बिनः सीर्का विषयदृष्णा मे विरामं नैव गच्छति व्यर्थं गतं यौवनं मे जरा च समुपस्थिता तपोबलविहीनस्य मम नान्योऽस्ति रक्षकः तस्मात् त्वामेव गोविन्द शरण्यं शरणं भजे त्वां विना मे गतिर्नास्ति सत्यं सत्यं वदाम्यहम् निर्गच्छत्यन्ति मे श्वासे कालक्रस्ते कलेबरे दीनस्य मम भीतस्य शरणं भव माधव कृपणाक्रन्दनं नाम स्तोत्रं प्रेमिककीर्तितं निद्रारम्भे पठन् भक्त्या न मृत्युवशमाप्नुयात् राधे कृष्ण।